त्वाम् देवेगम् शरणमहम् प्रपद्ये सुतरसि तरसे नमः अग्रे त्वम् पादयानद्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पोश्च पृथ्वे बहुलान पूर्वे भवातोकाय तनयाय शंयोः विश्वानि नो दुर्गः जातवेदः सिन्धुम् न नावातुरिताति पर्षे अग्ने अत्रिवन्मनसा गृणानो अस्माकम् बोध्यपिता तनूनाम् पृतनाजितगुम् सह मानवुग्रमग्निगुम् हुवेम परमात्सधस्थात् स नः पर्षदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः रत्नोषितमेड्यो अद्धरेषु सनाच्च होतानभ्यश्च सत्से स्वाञ्चाग्ने तनुवम् विप्रयस्वास्मभ्यम् च सौभगमायजस्व गोभर्जष्टमयजो निषक्तम् तवेन्द्रविष्टारनुसञ्चरेम नाकस्य पृष्ठमभिसंवसादो वैष्णवेन् लोक इह मादयन्ताम् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गा